श्री गुरुभ्यो नमः हरिः ओम श्री गणेशाय नमः श्रीमात्रे नमः ओम लब्धलीलायै नमः ओम श्रीमद्देवी भागवत महापुराण मूल पारायणं स्कंदं 3 अध्यायं 9 मुग्गुणं ओम नमश्चण्डिकायै नारद उवाच गुणानां लक्षणं तात भवता कथितं किल न तृप्तोऽस्मि पिबग्मिष्टं त्वन्मुखात् प्रच्युतं रसं गुणानां तु परिज्ञानं यथावदनुवर्णय येनाहं परमां शान्तिमधिगच्छामि चेतसि व्यासोवाच इति पृष्ठत् पुत्रेण नारदेन महात्मना उवाच च जगत्कर्ता रजोगुणसमुद्भवः ब्रह्मोवाच शृणु नारद वक्ष्यामि गुणानां परिवर्णनं सम्यक् नाहं विजानामि यथा मति वदामि ते सत्वं तु केवलं नैव कुत्रापि परिलक्ष्यते मिश्रीभावस्तु तेषां वै मिश्रत्वं प्रतिभाति वै यथा काचिद्वरा नारी सर्वभूषणभूषिता हावभावयुता कामं भर्तृप्रीतिकरी भवेत् माता पितृ तथा सैव बन्धुवर्गस्य प्रीतिता दुःखं मोहं सपत्नीषु जनयत्यपि सैव हि एवं सत्त्वेन तेनैव स्त्रीत्वमापादितेन च रजसश्चैव जनिता वृत्तिरन्यथा रजसा स्त्रीकृतेनैव तमसा च तथा पुनः अन्योन्यस्य समायोगादन्यथा प्रतिभाति वै अवस्थानात् स्वभाव यथा रूपवती नारी यौवनेन विभूषिता लज्जा माधुर्ययुक्ता च तथा विनय संयुता कामशास्त्रविधिज्ञा च धर्मशास्त्रेऽपि सम्मता भर्तृप्रीतिकरी भूत्वा सपत्नीनां च दुःखदा मोहदुःखस्वभावस्था सत्त्वस्तेत्युच्यते जनैः तथा सत्त्वं विकुर्वाणम् अन्ये भावं विभाति वै क्षौरैरुपधृतानां हि साधूनां सुखदा भवेत् दुःखमूढा च तस्यूनां सैवसेना तदा गुणां विपरीतप्रतीतिं वै जनयन्ति स्वभावतः यथा च दुर्दिनं जातं महामेघगणावृतं यदेत्कर्षकाणां वै तदेवातीव दुर्दिनं बीजोपभास्करयुक्तानां सुखदं प्रभवत्युत अप्रच्छन्नग्रहाणां च दुर्भगानां विशेषतः तृणकाष्ठगृहीतानां दुःखदं गृहमेदिनं प्रोषितभर्तृकाणां वै मोहदं प्रवदन्त्यपि स्वभावस्था गुणा सर्वे विपरीता विभान्ति वै लक्षणानि पुनस्तेषां शृणुपुत्र प्रवीम्यहं लघुप्रकाशकं सत्वं निर्मलं विशतं सदा यदाङ्गानि लघुन्येव नेत्रादीनीन्द्रियाणि च निर्मलं च तथा चेतो गृह्णाति विषयान्नवान् तदा सत्वं शरीरे वै मन्दव्यं च यदा तदुत्कटं जातं देहे यस्य च कस्यचित् कलिमृगयते कर्तुं गन्तुं ग्रामान्तरं तथा सलचित्तश्च सोद्यर्थं विवादे चोद्यतस्तथा गुरुमावरणं कामं तमो भवति तद्यदा तदाङ्गानि गुरूण्याशु प्रभवन्त्यावृतानि च इन्द्रियाणि मनःशून्यं निद्रां नैवापि न वाञ्छते गुणानां लक्षणाम् एवं विज्ञेया नेह नारद उवाच विभिन्नलक्षणा प्रोक्ताः पितामहगुणास्त्रयः कथमेतत्र संस्थाने कार्यं कुर्वन्ति शाश्वतं परस्परं मिलित्वा हि विभिन्ना शत्रवः किल एकत्रस्था कथं प्रदीपच्च यथा कार्यं प्रकरोद्यर्थदर्शनं वर्तिस्तैलं यथार्चिच्छत् वृद्धाच्च परस्परं वृद्धं हि तथा तैलमग्निना सह सङ्गतं तैलं वर्धि विरोध्येव भावकोऽपि परस्परम् एकत्रस्था पदार्थानां
प्रकुर्वन्ति प्रदर्शनं नारद उवाच एवं प्रकृतिजा प्रोक्ता गुणा सत्यवती सुत विश्वस्य कारणं ते वै मया पूर्वं यथा श्रुतं व्यास उवाच इत्युक्तं नारदेन त मम सर्वं सविस्तरं गुणानां लक्षणं सर्वं कार्यं चैव विभागशः आराध्य परमा शक्तिः यया सर्वमिदं ततं सगुणा निर्गुणा चैव कार्यभेदे करोत्येषा महामाया विश्वं सदसदात्मकं ब्रह्मा विष्णुस्तथा रुद्रः सूर्यचन्द्रशचीपतिः अश्विनौ वसवत्वष्टा कुबेरो यादसाम्पतिः वह्निर्वायुस्तथा पूषा सेनानीश्च विनायकः सर्वे शक्तियुता शक्ताः कर्तुं कार्याणि स्वानि च अन्यथा तेभ्यः शक्ता वै प्रस्पन्दितुं मनीश्वराः सा चैव कारणं राजन् जगतः परमेश्वरी समाराधयतां भूप कुरु यज्ञं जनाधिप पूजनं परया भक्त्या तस्या एव विधानतः महालक्ष्मी महाकाली तथा महासरस्वती ईश्वरी सर्वभूतानां सर्वकारणकारणम् नाम उच्चारणमात्रेण वाञ्छितार्थफलप्रदा देवैराराधिता पूर्वं ब्रह्मविष्णुमहेश्वरैः मोक्षकामैश्च विविधैः तापसैर्विजितात्मभिः अस्पष्टमपि यन्नाम प्रसङ्गेनापि भाषितं ददाति वाञ्छितानर्थान् दुर्लभानपि सर्वदा ये ये इति भयार्तेन दृष्ट्वा व्याघ्रादिकं वने बिन्दुहीनमपि युक्तं वाञ्छितं प्रददाति वै तत्र सत्यव्रतस्यैव दृष्टान्तो नृपसत्तम प्रत्यक्ष एव चास्माकं मुनीनां भावितात्मनां ब्राह्मणानां समाजेषु तस्योदाहरणं बुधैः कथ्यमानं मया राज्यं श्रुतं सर्वं सविस्तरम् अनक्षरो महामूर्खो नाम्ना सत्यव्रतो द्विजः श्रुत्वाक्षरं कोलमुखात् समुच्चार्य स्वयं ततः बिन्दुहीनं प्रसङ्गेन जातोऽसौ विबुधोत्तमः एकारोच्चारणात् देवी दुष्टा भगवती तदा सकारकविराजं तं दयाद्रा परमेश्वरी इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां तृतीयस्कन्धे गुणपरिज्ञानवर्णनं नाम नवमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।